विश्वन्दर्पणदृश्यपारनगरे तुल्यं निजान्तर्गतम् पश्यन्नात्मनिमायका बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमगे स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावी भविजृम्भवेत्यपि महायोगी भगस्वेच्छया तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मगमसत्कल्पार्थकं भासते साक्षात्तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात्करणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये नानाच्छिद्रगडोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्तु तु चक्षुराधिकरणाद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्द्रसदृशो मागासपाच्छाददात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमगे यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रतादिषु तथा सर्वास्वस्थास्वपि या वृत्तास्मनुवर्तमानमहमित्यन्तस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां य मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रतिवाग एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये भूरम्भास्त्यनलो निलोऽम्बरमहर्नाथो हिमांशुः पुमान् इत्याभाजचराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभोः तस्मै श्रीगुरुमूर्तये नमगिदं श्रीदक्षिणामूर्तये सर्वात्मत्मविदं स्फुटीकृतमिदं यस्मादपुष्पिं स्तवे तेनास्य श्रवणात् तदर्थपरणात् ध्यानाच्च सङ्कीर्तनात् सर्वात्मत्परमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्धि तत्पुररष्टदा परिणतं चैश्वर्यमव्याहतम्।